अथैकोनत्रिंशोऽध्यायः। प्राचीनबर्हिर्वाच भगवंस्ते वचोऽस्माभिर्न सम्यगवगम्यते कवयस्तद्विजानन्ति न वयं कर्ममोहितः। नारद उवाच पुरुषं पुरं जनं विद्याद्यद्यद्व्यक्त्यात्मनः पुरम् एक द्वित्री चतुष्पादं बहुपादमुपादकम् यो विज्ञाता हृतस्तस्य पुरुषस्य सखेश्वरः यन्न विज्ञायते पुंभिर्नामभिर्वा क्रियागुणैः यदा जिगृक्षन् पुरुषः कार्त्स्येन प्रकृतेर्गुणान् नवद्वारं द्विहस्ताङ्घ्रि तत्रामनुतसाद्विति बुद्धिं तु प्रमदां विद्यान्ममाहमिति यत्कृतं यामधिष्ठाय देहेऽस्मिन् पुमान् भुङ्क्ते क्षभिर्गुणान् सखाय इन्द्रियगणा ज्ञानं कर्म च यत्कृतं सख्यस्तद्वृत्तयः प्राणः पञ्चवृत्तिर्यथोरगः बृहद्बलं मनोविद्यादुभयेन्द्रियनायकम् पञ्चालः पञ्चविषया यन्मध्ये नवखं पुरम् अक्षिणी नासिके कर्णौ मुखं शिश्नबुधाविति द्वे द्वे द्वारौ बहिर्याति यस्तदिन्द्रियसंयुतः अक्षिणी नासिके आस्यमिति पञ्चपुरकृतः दक्षिणा दक्षिणः कर्ण उत्तराच्चोत्तरस्मृतः पश्चिमे इत्यथोद्वारौ गुदं शिश्नमिहोच्यते खद्योताविर्मुखी चात्र नेत्रे एकत्र निर्मिते रूपं विभ्राजितं ताभ्यां विचष्टेच्चक्षुषेश्वरः नलिनी नालिनी नासे गन्धः सौरभ उच्यते घ्राणोऽवधूतो मुख्यास्यं विपणो वाग्रसविद्रसाः आपणो व्यवहारोऽत्र चित्रमन्दो बहूदनं पितृहुर्दक्षिणः कर्ण उत्तरो देवः स्मृतः प्रवृत्तं च निवृत्तं च शास्त्रं पञ्चालसंज्ञितम् पितृयानं देवयानं श्रोत्राच्छ्रुतधराद्व्रजेत् आसुरीमेढमर्वाग्द्वार्व्यवायो ग्रामीणां रतिः उपस्थो दुर्मदप्रोक्तो निर्वृतिर्गुद उच्यते वैशसं नरकं पायुर्लुब्धकोन्धौ तु मे शृणु हस्तपादौ पुमांस्ताभ्यां युक्तो याति करोति च अन्तःपुरं च हृदयं विशुचिर्मन उच्यते तत्र मोहं प्रसादं वा हर्षं प्राप्नोति तद्गुणैः यथा यथा विक्रियते गुणाक्तो विकरोति वा तथा तथोपद्रष्टात्मा तद्वृत्तिरनुकार्यते देहो रथस्त्विन्द्रियाश्वः संवत्सरयो गतिः विकर्मचक्रस्त्रिगुणध्वजः पञ्चासु बन्धुरः मनोरश्मिर्बुद्धिसूतो हृन्नीडो द्वन्द्वकूबरः पञ्चेन्द्रियार्थप्रक्षेपः सप्तधातुवरूथकः आकूतिर्विक्रमो बाह्यो मृगतृष्णां प्रधावति एकादशेन्द्रियचमूः पञ्चसूना विनोदकृत् संवत्सरश्चण्डवेगः कालो येनोपलक्षितः
तस्याहानीह गन्धर्वा गन्धर्व्यो रात्रयः स्मृतः परन्त्यायुः षष्ट्युत्तरशतत्रयम् कालकन्या जरा साक्षाल्लोकस्तां नाभिनन्दति स्वसारं जगृहे मृत्युः शयाय यवनेश्वरः आदयो व्यादयस्तस्य सैनिका यवनाश्चरः भूतोपसर्गाशुरयः प्रज्वारो द्विविधो ज्वराः एवं बहुविधैर्दुःखैर्दैवभूतात्मसम्भवैः क्लिश्यमानः शतं वर्षं देहे देहि तमोवृतः प्राणेन्द्रियमनोधर्मानात्मन्यस्य निर्गुणः शेते कामलवान्ध्यायन्ममाहमिति कर्मकृत् यदात्मानमविज्ञाय भगवन्तं परं गुरुं पुरुषस्तु सज्जेत गुणेषु प्रकृते स्वदृक् गुणाभिमानी स तदा कर्माणि कुरुते वशः शुक्लं कृष्णं लोहितं वा यथा कर्माभिजायते शुक्लात् प्रकाशभूयिष्ठान् लोकान् नाप्नोति कर्हि चेत् दुःखोदरकान् क्रियायास्तमः शोकोत्कटान् क्वचित् क्वचित् पुमान् क्वचिच्च स्त्री क्वचिन्नो भयमन्ददीः देवो मनुष्यस्तिर्यग्वा यथा कर्मगुणं भवः शुत्परीतो यथा दीनः सारमेयो गृहं गृहं चरन् विन्दति यद्दिष्टं दण्डमोदनमेव वा तथा कामाशयो जीव उच्चावचपथा भ्रमन् उपरि यदो वा मध्ये वा याति दिष्टं प्रियाप्रियं दुःखेष्वेकतरेणापि दैवभूतात्महेतुषु जीवस्य न व्यवच्छेदः स्याच्चित्तत्तत्प्रतिक्रिया यथा हि पुरुषो भारं शिरसा गुरुमुद्वहन् तं स्कन्धेन स आदत्ते तथा सर्वः प्रतिक्रियः नैकान्ततप्रतीकारः कर्मणां कर्म केवलम् स्वयं ह्यविद्योपसृतं स्वप्ने स्वप्न इवानग अर्थे ह्यविद्यमानेऽपि संसृतिर्न निवर्तते मनसा लिङ्गरूपेण स्वप्ने विचरतो यथा अथात्मनोऽर्थभूतस्य यतो नर्थपरम्परा संसृतिस्तद्व्यवच्छेदो भक्त्या परमया गुरौ वासुदेवे भगवति भक्तियोगः समाहितः सद्रीचीनेन वैराग्यं ज्ञानं च जनयिष्यति सोचिरादेव राजर्षे स्यादच्युतकथाश्रयः शृण्वतः श्रद्दधानस्य नित्यदा स्यादधीयतः यत्र भागवता राजन् साधवो विशदाशयः भगवद्गुणानुकथन श्रवणव्यग्रचेतसः तस्मिन्महन्मुखरिता मधुविच्चरित्र पीयूषशेषसरितः परितस्रवन्ति ताये पिबन्त्य वितृपो नृपगाढकर्णैस्तान्न स्पृशन्त्य शनतृद्भयशोकमोहः एतैरुपद्रुतो नित्यं
जीवलोकस्वभावजैः न करोति हरिर्नूनं कथामृतनिधौ रतिम् प्रजापतेः पतिः साक्षात् भगवान् गिरिशो मनुः दक्षादयः प्रजाध्यक्षा नैष्ठिकाः सनकादयः मरीचिरत्र्यङ्गिरसौ पुलत्स्य पुलः क्रतुः भृगुर्वसिष्ठ इत्येते वदन्ता ब्रह्मवादिनः अद्यापि वाचस्पतयस्तपो विद्या समाधिभिः पश्यन्तोऽपि न पश्यन्ति पश्यन्तं परमेश्वरम् शब्दब्रह्मणि दुष्पारे चरन्त उर्विस्तरे मन्त्रलिङ्गैर्व्यवच्छिन्नं भजन्तो न विदुः परम् यदा यमनुगृह्णाति भगवानात्मभावितः स जहाति मतिं लोके वेदे च परिनिष्ठिताम् तस्मात् कर्मसु बर्हिष्मन्नज्ञानादर्थकाशिषु मार्थदृष्टिं कृता श्रोत्रस्पर्शिष्वस्पृष्टवस्तुषु स्वं लोकं न विदुस्ते वै यत्र देवो जनार्दनः आहुर्धूम्रधियो वेदं सकर्म कमतद्विदः आश्चर्यदर्भिप्रागग्रैः कार्ष्णेन क्षितिमण्डलम् स्तब्धो बृहत्पदान्मानि कर्मणा वैषि यत्परम् तत्कर्म हरितोषं यत्सा विद्या तन्मतिर्यया हरिर्देहभृतामात्मा स्वयं प्रकृतिरीश्वरः तत्पादमूलं शरणं यतक्षेमो नृणामिह स वै प्रियतमश्चात्मा यतो न भयमन्वपि इति वेद स वै विद्वान् यो विद्वान् स गुरुर्हरिः नारद उवाच प्रश्न एवं हि सञ्छिन्नो भवतः पुरुषर्षभ अत्र मे वदतो गुह्यं निशामय सुनिश्चितम् क्षुद्रञ्चरं सुमनसां शरणे मिथित्वा रक्तं षडङ्घ्रिगणसामसुलुब्धकर्णम् अग्रे वृकान् सुतृपो विगणय्ययान्तम् पृष्ठे मृगं मृगयलुब्धकबाणभिन्नम् अस्यार्थः सुमनः सधर्मणां स्त्रीणां शरण आश्रमे पुष्पमधुगन्धवच्छुद्रतमं काम्यकर्मविपाकजं कामसुखलवं जैह्योपस्थ्यादि विचिन्वन्तं मिथुनीभूय तदभिनिवेशितमनसं षडङ्घ्रिगणसामगीत वदति मनोहर वनितादिजनालापेष्वतितरामति प्रलोभित कर्णमग्रे वृकयूथवदात्मन् आयुर्हरतो रात्रान्तान् काललव विशेषान् विगणय्य गृहेषु विहरन्तं पृष्ठत एव परोक्षमनुप्रवृत्तो लुब्धकाः वृतान्तोऽन्तःशरेण यमिह पराविद्यते तमिममात्मानमहो राजन् भिन्न हृदयं द्रष्टुमर्हसीति सत्वं विचक्ष्य मृगचेष्टितमात्मनोऽन्तश्चित्तं नियच्छ हृदिकर्णधुनिं च चित्ते जह्यङ्गनाशममसत्तमयूथगाथं प्रीणीहि हंस शरणं विरमक्रमेण राजोवाच
श्रुतमन्वीक्षितं ब्रह्मन् भगवान् यदभाषत नैतज्जानन्त्युपाध्यायः किं न ब्रूयुर्विदुर्यदि संशयोऽत्र तु मे विप्र सञ्छिन्नस्तत्कृतो महान् ऋषयोऽपि हि मुह्यन्ति यत्र नेन्द्रियवृत्तयः कर्माण्यारभते येन पुमानीह विहायतम् अमुत्राण्येन देहेन जुष्टानि स यदश्नुते इति वेदविदां वादः श्रूयते तत्र तत्रः कर्म यत्क्रियते प्रोक्तं परोक्षं न प्रकाश्यते। नारद उवाच येनैवारभते कर्म तेनैवामुत्र तत्पुमान् भुङ्क्ते ह्यव्यवधानेन लिङ्गेन मनसा स्वयम् शयानमिममुत्सृज्य श्वसन्तं पुरुषो यथा कर्मात्मन्याहितं भुङ्क्ते तादृशेनेतरेण वा ममैते मनसा यद्यदसावहमिति ब्रुवन् गृह्णीयात्तत्पुमान् राद्धं कर्म येन पुनर्भवः यथा नो मीयते चित्तमुभयैरिन्द्रिये हितैः एवं प्राग्देहजं कर्म लक्ष्यते चित्तवृत्तिभिः नानुभूतं क्वचानेन देहेना दृष्टमश्रुतं कदाचिदुपलभ्येत यद्रूपं यादृगात्मनि तेनास्य तादृशं राजल्लिङ्गिनो देहसम्भवम् षड्दत्स्वाननुभूतोऽर्थो न मनः स्प्रष्टुमर्हति मन एव मनुष्यस्य पूर्वरूपाणि शंसति भविष्यतश्च भद्रं ते तथैव न भविष्यतः अदृष्टमश्रुतं चात्र क्वचिन्मनसि दृश्यते यथा तथानुमन्तव्यं देशकालक्रियाश्रयम् सर्वे क्रमानुरोधेन मनसीन्द्रियगोचरः आयान्ति वर्गशो यान्ति सर्वे समनसो जनः सत्त्वैकनिष्ठे मनसि भगवत्पार्श्ववर्तिनि तमश्चन्द्रमसि वेदे मुपरज्यावभासते नाहं ममेति भावोऽयं पुरुषे व्यवधीयते यावद्बुद्धे मनोक्षार्थ गुणव्यूहो ह्यनादिमान् सुप्ति मूर्च्छोपतापेषु प्राणायनविघाततः नेहतेऽहमिति ज्ञानं मृत्यु प्रज्वारयोरपि गर्भे बाल्येऽप्यपौष्कल्यादेकादशविधं तदा लिङ्गं न दृश्यते योनः कुह्वां चन्द्रमसो यथा अर्थे ह्यविद्यमानेऽपि संसृतेर्न निवर्तते ध्यायतो विषयानस्य स्वप्नेनर्था गमो यथा एवं पञ्चविधं लिङ्गं त्रिवृट्षोडशविस्तृतम् एष चेतनया युक्तो जीव इत्यभिधीयते अनेन पुरुषो देहानुपादत्ते विमुञ्चते
हर्षं शोकं भयं दुःखं सुखं चानेन विन्दते। यथा तृणजलोकेयं नापयाप्यपयाति च न त्यजेन्म्रियमाणोऽपि प्राग्देहाभिमतिं जनः। यावदन्यं न विन्देत व्यवधानेन कर्मणां मन एव मनुष्येन्द्र भूतानां भवभावनम्। यदा क्षैश्चरितान् ध्यायन् कर्माण्याचिनुते सकृत् सति कर्मण्यविद्यायां बन्धः कर्मण्यनात्मनः। अतस्तदपवादार्थं भज सर्वात्मना हरिं पश्यंस्तदात्मकं विश्वं सित्युत्पत्त्युत्प्ययायतः। मैत्रेय उवाच भागवतमुख्यो भगवान् नारदो हंसयोर्गतिम् प्रदर्श्य यमुमामन्त्र्य सिद्धलोकं ततोऽगमत्। प्राचीनबर्हिराजर्षिः प्रजासर्गाभिरक्षणे आदिश्य पुत्रानगमत्तपसे कपिलाश्रमम्। तत्रैकाग्रमना वीरो गोविन्दचरणाम्बुजम् विमुक्तसङ्गोऽनुभजन् भक्त्या तत्साम्यतामगात्। एतदध्यात्मपारोक्ष्यं गीतं देवर्षिणा नग यश्रावयेद्य शृणुयात् सलिङ्गेन विमुच्यते। एतन्मुकुन्द यशसा भुवनं पुनानम् देवर्षिवर्यमुखनिःसृतमात्मशौचम्। यः कीर्त्यमानमधिगच्छति पारमेष्ठ्यम् नास्मिन् भवे भ्रमतिमुक्तसमस्तबन्धः। अध्यात्मपारोक्षमिदं मयाधिगतमद्भुतम् एवं स्त्रियाश्रमः पुंसश्चिन्नो मुत्र च संशयः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे विदुरमैत्रेयसंवादे प्राचीनबर्हिर्नारदसंवादो नामैकोनत्रिंशोऽध्यायः।